नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनं नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् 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 नमस्ते भगवन् देवलोकनाथ जगत्पते
क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम्
नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते
क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम् नमस्ते भगवन् देवलोकनाथ जगत्पते क्षीरोदवासिनं देवं शेषभोगानुशायिनम्